ओं गं गणपतये नमः। गुं गुरुभ्यो नमः। सं सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। अथ षष्ठमोऽध्यायः। ऋषिरुवाच इत्याकर्ण्यवचो व्यासदूतो मर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तरात्। तस्य दूतस्य तद्वाक्यमाकर्णासुरराट्। न क्रोधः प्राह दैत्यानामधिपं धूम्रलोचनम्। हे धूम्रलोचनाशु त्वं ससैन्यपरिवारितः तामानय बलाद्दुष्टां केशाकर्षणविह्वलां तत्परित्राणदः कश्चिद्यदि वोत्तिष्ठते वरः सहन्तव्यो मरोवापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतषष्ठ्या सहस्राणामसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्छैप्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत्प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्न याम्येषा केशाकर्षणविह्वलां। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किन्ते करोम्यहं। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मसा चकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततो धुतसडः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्याः सवाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् जघान स महासुरान् केषाञ्चित्पाटयामासा नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् पिच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरङ्कोष्ठादन्येषां धुतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयतं कृत्स्नं देवी केसरिना तव चुकोपधैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुलैः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये षष्ठमः। जगदम्बार्पणमस्तु।